नारायण अखिल गुरो भगवन् नमस्ते। नमस्ते दशकं 10 सृष्टि भेदाः वैकुंठवर्धित बलोथ वैकुंठवर्धित बलोत भवत्प्रसादात् भवत्प्रसादात् वैकुंठवर्धित बलोत वैकुंठवर्धित बलोत भवत्प्रसादात् भवत्प्रसादात् अम्बोजयो निरसृजत् अम्बोजयो निरसृजत् किल जीवदेहान् किल जीवदेहान् अम्बोजयो निरसृजत् अम्बोजयो निरसृजत् किल जीवदेहान् किल जीवदेहान् स्थास्नूनि भूरुहमयानि तास्नूनि भूरुहमयानि तथातिरश्चाम् तथातिरश्चाम् स्थास्नूनि भूरुहमयानि तास्नूनि भूरुहमयानि तथातिरश्चाम् तथातिरश्चाम् जातिर्मनुष्यनिवहान् जातिर्मनुष्यनिवहान् अपि देवभेदान् अपि देवभेदान् जातिर्मनुष्यनिवहान् जातिर्मनुष्यनिवहान् अपि देवभेदान् अपि देवभेदान् वैकुण्ठवर्धितबलोऽथ भवत्प्रसादात् वैकुण्ठवर्धितबलोत भवत्प्रसादात् अम्बोजयो निरसृजत् किल जीवदेहान् अम्बोजयो निरसृजत् किल जीवदेहान् स्थास्नूनि भूरुहमयानि तथातिरश्चाम् तास्नूनि भूरुहमयानि तथातिरश्चाम् जातिर्मनुष्यनिवहानपि देवभेदान् जातिर्मनुष्यनिवहान् अभिदेवभेदान् वैकुण्ठवर्धितबलोऽथ भवत्प्रसादात् अम्बोजयो निरसृजत् किल जीवदेहान् स्थास्नूनि भूरुहमयानि तथातिरश्चाम् जातिर्मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मि मतिराग मिथ्याग्रहास्मि मतिराग विकोपभीतिः विकोपभीतिः मिथ्याग्रहास्मि मतिराग मिथ्याग्रहास्मि मतिराग विकोपभीतिः विकोपभीतिः अज्ञानवृत्तिमिति पञ्च अज्ञानवृत्तिमिति पञ्च विधांस सृष्ट्वा विदांस सृष्ट्वा अज्ञानवृत्तिमिति पञ्च अज्ञानवृत्तिमिति पञ्च विधांस सृष्ट्वा विदांस सृष्ट्वा उद्दामतामसपदार्थ उत्तामतामसपदार्थ विधानदूनः विदानदूनः उद्दामतामसपदार्थ धामतामसपदार्थ विधानदूनः विधानदूनः स्तेने त्वदीयचरण तेने त्वदीयचरण स्मरणं विशुद्ध्यै स्मरणं विशुद्ध्यै स्तेने त्वदीयचरण तेने त्वदीयचरण स्मरणं विशुद्ध्यै स्मरणं विशुद्ध्यै
मिथ्याग्रहास्मि मतिरागविकोपभीतिः मिथ्याग्रहास्मि मदिराग विकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां ससृष्ट्वा अज्ञानवृत्तिमिति पञ्चविधं ससृष्ट्वा उद्दामतामसपदार्थविधानदूनः उद्दामतामसपदार्थविधानतूनः तेने त्वदीयचरणस्मरणं विशुद्ध्यै तेने त्वदीयशरणं स्मरणं विशुद्ध्यै मिथ्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां ससृष्ट्वा उद्धामतामसपदार्थविधानदूनः तेने त्वदीयचरणस्मरणं विशुद्ध्यै तावत् ससर्ज मनसा तावत् ससर्ज मनसा सनकं सनन्दम् तनकं सनन्दम् तावत् ससर्ज मनसा तावत् ससर्ज मनसा सनकं सनन्दम् तनकं सनन्दम् भूयः सनातनमुनिं च भूयः सनातनमुनिं च सनत्कुमारम् सनत्कुमारम् भूयः सनातनमुनिं च भूयः सनातनमुनिं च सनत्कुमारम् सनत्कुमारम् ते सृष्टिकर्मणि तु तेन ते सृष्टिकर्मणि तु तेन नियुज्यमानाः नियुज्यमानाः ते सृष्टिकर्मणि तु तेन ते सृष्टिकर्मणि तु तेन नियुज्यमानाः नियुज्यमानाः त्वत्पादभक्तिरसिका त्वत्पादभक्तिरसिका जुगृहोर्नवाणीम् जुहुर्हुर्नवाणिम् त्वत्पादभक्तिरसिका त्वत्पादभक्तिरसिका जुगृहोर्नवाणीम् जुगृहुर्नवाणिम् तावत् ससर्ज मनसा सनकं सनन्दम् तावत् ससर्ज मनसा सनकं सनन्दम् भूयः सनातनमुनिं च सनत्कुमारम् भूयः सनातनमुनिं च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानाः ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जुगृहोर्नवाणीम् त्वत्पादभक्तिरसिका जुहुर्नवाणिम् तावत् ससर्ज मनसा सनकं सनन्दम् भूयः सनातनमुनिं च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जुगृहोर्नवाणीम् तावत् प्रकोपमुदितम् तावत् प्रकोपमुदितम् प्रतिरुन्धतोऽस्य प्रतिरुन्धतोऽस्य तावत् प्रकोपमुदितम् तावत् प्रकोपमुदितम् प्रतिरुन्धतोऽस्य प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृडो भ्रूमध्यतो जनिमृडो भवदेकदेशः भवदेकदेशः भ्रूमध्यतो जनिमृडो भ्रूमध्यतो जनिमृडो भवदेकदेशः भवदेकदेशः नामानि मे कुरु पदानि नामानि मे गुरुपदानि चहाविरिञ्चे चहाविरिञ्चे नामानि मे कुरु पदानि
నామాని మే గురుపదాని చహావిరించే చహావిరించే త్యాదౌరురోద కిల తేన యాదౌ రురోద కిల తేన సరుద్రనామా సరుద్రనామా త్యాదౌరురోద కిల తేన యాదౌ రురోద కిల తేన సరుద్రనామా సరుద్రమా తావత్ ప్రకోపముదితం ప్రతిరుంధతోస్య తావత్ ప్రకోపముదితం ప్రతిరుందతోస్య భ్రూమధ్యతో జనిమృడో భవదేకదేశః భ్రూమధ్యతో జనిమృడో భవదేగదేశః నామాని మే కురు పదాని చ హావిరించే నామాని మే గురుపదాని చ హావిరించే త్యాదౌరురోద కిల తేన సరుద్రనామా యాదౌ రురోద కిల తేన సరుద్రనామా తావత్ ప్రకోపముదితం ప్రతిరుంధతోస్య భ్రూమధ్యతో జనిమృడో భవదేకదేశః నామాని మే కురు పదాని చ హావిరించే త్యాదౌరురోద కిల తేన సరుద్రనామా ఏకాదశాహ్వయతయా చ ఏకాదశాద్వయదయాశ్చ విభిన్నరూపం విభిన్నరూపం ఏకాదశాహ్వయతయా చ ఏకాదశాహ్వయదయాశ్చ విభిన్నరూపం విభిన్నరూపం రుద్రం విధాయ దయితా రుద్రం విదాయ దయితా వనితాశ్చ దత్వా వనితాశ్చ తత్వా రుద్రం విధాయ దయితా రుద్రం విదాయ దయితా వనితాశ్చ దత్వా వనితాశ్చ తత్వా తావంత్యదత్త చ పదాని తావంత్యతత్త చ పదాని భవత్ప్రణున్నః భవత్ప్రణున్నః తావంత్యదత్త చ పదాని తావంత్యదత్త చ పదాని భవత్ప్రణున్నః భవత్ప్రణున్నః ప్రాహ ప్రజా విరచనాయ ప్రాహ ప్రజా విరచనాయ చ సాదరం తం చ సాదరం తం ప్రాహ ప్రజా విరచనాయ ప్రాహ ప్రజా విరచనాయ చ సాదరం తం చ సాదరం తం ఏకాదశాహ్వయతయా చ విభిన్నరూపం ఏకాదశాహ్వయదయా చ విభిన్నరూపం రుద్రం విధాయ దయితా వనితాశ్చ దత్వా రుద్రం విదాయ దయితా వనితాశ్చ తత్వా తావంత్యదత్త చ పదాని భవత్ప్రణున్నః తావంత్యదత్త చ పదాని భవత్ప్రణున్నః ప్రాహ ప్రజా విరచనాయ చ సాదరం తం ప్రాహ ప్రజా విరచనాయ చ సాదరం తం ఏకాదశాహ్వయతయా చ విభిన్నరూపం రుద్రం విధాయ దయితా వనితాశ్చ దత్వా తావంత్యదత్త చ పదాని భవత్ప్రణున్నః ప్రాహ ప్రజా విరచనాయ చ సాదరం తం రుద్రాభిసృష్టభయదా రుద్రాభిషిష్టభయదా కృతిరుద్రసంఘ కృతిరుద్రసంగ రుద్రాభిసృష్టభయదా రుద్రాభిషిష్టభయదా కృతిరుద్రసంఘ కృతిరుద్రసంగ సంపూర్యమాణ భువన సంపూర్యమాణ భువన
त्रयभीतचेताः त्रयभीतचेताः सम्पूर्यमाणभुवन सम्पूर्यमाणभुवन त्रयभीतचेताः त्रयभीतचेताः मामा प्रजा सृजतपश् मामा प्रजा सृजतपस् चरमङ्गलायेत् चरमङ्गलायेत् मामा प्रजा सृजतपश् मामा प्रजा सृजतपस् चरमङ्गलायेत् चरमङ्गलायेत् याचष्टतं कमलभूर् याचष्टतं कमलभूर् भवदीरितात्मा भवदीरितात्मा याचष्टतं कमलभूर् याचष्टतं कमलभूर् भवदीरितात्मा भवदीरितात्मा रुद्राभिसृष्टभयदा कृतिरुद्रसङ्घ रुद्राभिसृष्टभयदा कृतिरुद्रसङ्ग सम्पूर्यमाणभुवनत्रयभीतचेताः सम्पूर्यमाणभुवन त्रयभीतचेताः मामा प्रजा सृजतपश्चरमङ्गलायेत् मामा प्रजा सृजतपश्चरमङ्गलायेत् याचष्टतं कमलभूर्भवदीरितात्मा याचष्टतं कमलभूर्भवदीरितात्मा रुद्राभिसृष्टभयदा कृतिरुद्रसङ्घ सम्पूर्यमाणभुवनत्रयभीतचेताः मामा प्रजा सृजतपश्चरमङ्गलायेत् याचष्टतं कमलभूर्भवदीरितात्मा तस्यातसर्गरसिकस्य तस्यादसर्करसिकस्य मरीचिरत्रिः मरीचिरत्रिः तस्याथ सर्गरसिकस्य तस्यादसर्गरसिकस्य मरीचिरत्रिः मरीचिरत्रिः तत्राङ्गिराः क्रतुमुनेः तत्राङ्गिरा क्रतुमुनिर् पुलः पुलस्त्यः पुलः पुलस्त्यः तत्राङ्गिराः क्रतुमुनेः तत्राङ्गिरा क्रतुमुनिर् पुलः पुलस्त्यः पुलः पुलस्त्यः अङ्गादजायत मृगुश्च अङ्गादजायत भृगुश्च वसिष्ठदक्षौ वसिष्ठदक्षौ अङ्गादजायत भृगुश्च अङ्गादजायत भृगुश्च वसिष्ठदक्षौ वसिष्ठदक्षौ श्रीनारदश्च भगवन् श्रीनारदश्च भगवन् भवदङ्घ्रिदासः भवदङ्घ्रिदासः श्रीनारदश्च भगवन् श्रीनारदश्च भगवन् भवदङ्घ्रिदासः भवदङ्घ्रिदासः तस्याथ सर्गरसिकस्य मरीचिरत्रिः तस्यादसर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिराः क्रतुमुनिः पुलः पुलस्त्यः तत्राङ्गिरा क्रतुमुनिर् पुलः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः श्रीनारदश्च भगवन् भवदङ्घ्रिदासः
तस्याथ सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिराः क्रतुमुनिः पुलहः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षो श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकानभिसृजन् धर्मादिकानभिसृजन् नतकर्धमं च नतगर्दमं च धर्मादिकानभिसृजन् धर्मादिकानभिसृजन् नथकर्दमं च नतगर्दमं च वाणीं विधाय विधिरम् वाणीं विदाय विधिरङ् गजसङ्कुलोऽभूत् गजसङ्कुलोऽभूत् वाणीं विधाय विधिरम् वाणीं विदाय विधिरङ् गजसङ्कुलोऽभूत् गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्ष त्वद्बोधितैः सनकदक्ष मुखैस्तनूजैः मुखैस्तनूजैः त्वद्बोधितैः सनकदक्ष त्वद्बोधितैः सनकदक्ष मुखैस्तनूजैः मुखैस्तनूजैः उद्बोधितश्च विरराम उद्बोधितश्च विरराम तमो विमुञ्चन् तमो विमुञ्चन् उद्बोधितश्च विरराम उद्बोधितश्च विरराम तमो विमुञ्चन् तमो विमुञ्चन् धर्मादिकानभिसृजन्नतकर्धमं च धर्मादिकानभिसृजन्नतगर्दमं च वाणीं विधाय विधिरङ्गजसङ्कुलोऽभूत् वाणीं विदाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन् उद्बोधितश्च विरराम तमो विमुञ्चन् धर्मादिकानभिसृजन्नथ कर्दमं च वाणीं विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन् वेदान् पुराणविवहान् वेदान् पुराणनिवहान् अपि सर्वविद्याः अपि सर्वविद्याः वेदान् पुराणनिवहान् वेदान् पुराणनिवहान् अपि सर्वविद्याः अपि सर्वविद्याः कुर्वन्निजाननगणच् कुर्वन्निजाननगणाः चतुराननोऽसौ चतुराननोऽसौ कुर्वन्निजाननगणच् कुर्वन्निजाननगणाः चतुराननोऽसौ चतुराननोऽसौ पुत्रेषु तेषु विनिधाय पुत्रेषु तेषु विनिदाय ससर्गवृद्धिम् ससर्गवृद्धिम् पुत्रेषु तेषु विनिधाय पुत्रेषु तेषु विनिदाय ससर्गवृद्धिम् ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्। अप्राप्नुवंस्तव पदाम्। अप्राप्नुवंस्तव पदाम्। भुजमाश्रितो भूत् भुजमाश्रितो भूत् अप्राप्नुवंस्तव पदाम्। अप्राप्नुवंस्तव पदाम्
भुजमाश्रितो भूत् भुजमाश्रितो भूत् वेदान् पुराणनिवहान् अपि सर्वविद्याः वेदान् पुराणनिवहान् अपि सर्वविद्याः कुर्वन् निजाननगणचतुराननोऽसौ कुर्वन्निजाननगणाश्चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् पुत्रेषु तेषु विनीताय ससर्गवृत्तिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितो भूत् अप्राणुवंस्तव पदां भुजमाश्रितो भूत् वेदान् पुराणविवहान् अपि सर्वविद्याः कुर्वन्निजाननगणाचतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितो भूत् जानन्नुपायमथ देह जानन् उपायमददेह मजो विभज्य मजो विभज्य जानन्नुपायमथ देह जानन् उपायमददेह मजो विभज्य मजो विभज्य स्त्रीपुंसभावसभजन् स्त्रीपुंसभावं सम अदेनது स्त्रीपुंसभावसभजन् स्त्रीपुंसभावसभजन् मनुतद्वधूभ्याम् मनुतत्वदुभ्यां स्त्रीपुंसभावसभजन् स्त्रीपुंसभावसभजन् मनुतद्वधूभ्याम् मनुतत्वदुभ्यां ताभ्यां च मानुषकुलानि ताभ्यां च मानुषकुलानि विवर्धयंस्त्वम् विवर्धयंस्त्वं ताभ्यां च मानुषकुलानि ताभ्यां च मानुषकुलानि विवर्धयंस्त्वम् विवर्धयंस्त्वं गोविन्दमारुतपुराधी गोविन्दमारुदपुरादि परुन्धिरोगान् अरुन्दिरोगान् गोविन्दमारुतपुराधी गोविन्दमारुदपुरादि परुन्धिरोगान् परुन्दिरोगान् जानन्नुपायमथ देहमजो विभज्य जानन् उपायमददेह मजो विभज्य स्त्रीपुंसभावसभजन्मनुतद्वधूभ्याम् स्त्रीपुंसभावसभजन् मनुतत्वदुभ्याम् ताभ्यां च मानुषकुलानि विवर्धयंस्त्वम् ताभ्यां च मानुषकुलानि विवर्धयंस्त्वम् गोविन्दमारुतपुराधिपरुन्धिरोगान् गोविन्दमारुदपुरादिपरुन्दिरोगान् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावसभजन् मनुतद्वधूभ्याम् ताभ्यां च मानुषकुलानि विवर्धयंस्त्वम् गोविन्दमारुतपुराधिपरुन्धिरोगान् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द श्रीगुरुवायूरप्पा चरणं नारायण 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 नारायण